जब तक ये श्राद्ध नहीं होती है तब तक जो संतान है वो अशुद्ध होता है। संतान जब सपिंडी श्राद्ध को कर लेता है और गणेश गौरी का पूजन कर लेता है तो उसका घर शुद्ध होता है। तो सपिंडी श्राद्ध का जो क्रम है वह देखते हैं किस प्रकार से सपिंडी श्राद्ध के प्रयोग को किया जाए। भैया जल छिलकें। हरि ओम ओम पवित्रः पवित्रो वा सर्वावस्थांगतोऽपि वः यः स्मरेत पुंडरीकाक्षं सबाह्याभ्यंतरा शुचिः। तीन बार जल पिए। ओम केशवाय नमः, ओम माधवाय नमः, ओम नारायणाय नमः। हस्त प्रक्षाल हृषीकपतये नमः। ओम पवित्र स्थौ वैष्णव्यौ सवितुर्वा प्रसौद पुनाम छिद्रेण पवित्रेण सूरसरसमभीत सते पवित्रपते पवित्रपूतस्य यतकामः पुने तक्षकेऽहम्। होगा गुरु सरसो नमो नमस्ते गोविंद पुराण पुरुषोत्तम। इदं श्राद्धं ऋषिकेश रक्षत्वं सर्वतो दिशा। प्राच्यै नमः, अवाच्यै नमः, प्रतीच्यै नमः, उदीच्यै नमः, अंतरिक्षाय नमः, भूम्यै नमः। ओम सोमस्य नीवीरस विष्णो शर्मासि शर्मजवानस्य इन्द्रस्य योनिरस्याग्रसीयसक्राधि। नीवी कोष के भैया संकल्प करें। अद्य श्राद्धकर्ता माता उपमन्यु गोत्राणाम मातुः उपमन्यु गोत्रायाः सोनपति प्रेताया प्रेतत्व विमुक्ति पूर्वक अक्षय स्वर्गादि उत्तमोत्तम लोक फल प्राप्ति कामनया पितामही केवला देवी प्रपितामही अमकी देवी व्रत प्रपितामही अमकी देवी श्राद्ध संबंधी काल काम विश्वेदे पूर्वकाणाम सपिंडीकरण। भैया कह दिया श्राद्ध हम करिष्ये रह दिया। देवताभ्या पितृविश्व महायोगी देवचा नमा स्वाहायै स्वधायै नित्यमेव नमो नमः। पश्चिमाभिमुख भगवान नारायण के आसन। अरे हम कहे लग में बोली बैठा हूँ कहे धोतिया गंदी कर रहा है। मोक्ष के दाता प्रदाता भगवान श्री हरि विष्णु जी को कुछ स्वरूप में आवाहित करिए और इनका पूजन करिए। माता जी के कल्याण के लिए भगवान नारायण से प्रार्थना करिए। अद्य श्राद्धकर्ता मातुः उपमन्यु गोत्रायाः सोनपति प्रेताया पिंडीकरण निमित्तिक उपमन्यु गोत्राणां पितामही केवला देवी प्रपितामही अमकी देवी व्रत प्रपितामही अमकी देवी नाम श्राद्ध संबंधिनो विषवे देवा इदमासनं वो नमः। यो यस्य अस्माद्दुःखो यो यारातिः। अर्घपात्र ओम या दिव्यापा वैशा संबभूर्यान् प्रजा उद्भात वीर्या हिरण्यवर्णा यज्ञास्थानापा शिवासा गुंसोना स्ववा भवन्तु। अद्य श्राद्धकर्ता मातु वत्स उपमन्यु गोत्राया सोनपति प्रेताया सुबिंदीकरण निमित्तिक उपमन्यु गोत्राणाम पितामही प्रपितामही वृद्ध प्रपितामही नाम देवी नाम श्राद्ध संबंधिनो विषवे देवाय खस्तर्गो वो नमः। विषवे देवेभ्यास्तादमासी पूजयेत। पूजन करा जा गुरु। भगवान नारायण के स्वरूप का दर्शन मनन चिंतन करते हुए माता जी के मोक्ष प्राप्ति की कामना को करते हुए भगवान नारायण का पूजन अर्चन यजन करें। तनिक भूस्वामी के बिना लहाए रहे किनारे हो अगरबत्ती खोस दिया कर तो ले लेंगे। भूस्वामी के अलावा भोजन। चला संकल्प। अद्य श्राद्धकर्ता मातु उपमन्यु गोत्राय सोनपति प्रेताय च बिंदीकरण निमित्तिक उपमन्यु गोत्राणां पितामही केवला देवी प्रपितामही अमची देवी प्रपितामही अमची देवी नाम श्राद्ध संबंधिनो विश्वे देवाय तान गंध पुष्प धूप दीप तांबूल वसांतियो नमः। यथा चक्राय दो विष्णु त्रैलोक्यं परिरक्षति ओम मंडलम कोयन्तु सर्वभूतानि रक्षतु। इदमन्नम एतद् भूस्वामी पितृभ्यो नमः। पात्र लंबन भगवान नारायण को भोजन कराएं। भगवान नारायण के स्वरूप का दर्शन करते हुए कि भगवान जी को भोजन की थाली परोस करके भोजन कराने के लिए बैठे हुए हैं। पृथ्वीत पात्रम दौर विधानम ब्राह्मणस्य मुखे अमृते अमृतम जुहोम स्वाहा। इदं विष्णुर्विचक्रमे त्रेधानि तदेवतं समूलमथवागुं स्वाहा। कृष्ण हव्यमिदं रक्षमदीयां भोजन कराएं कि भगवान नारायण को भोजन कह के निवाला उनके मुख में डाल रहे। मन्नम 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 घीर माध्यम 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 जलि मापाई मापाई मापा भोजन इदम हव्यम इदम हव्यम इदम हव्यम नियोजस्मात् देखो व्यवहाराती ही अद्य श्राद्धकर्ता मातु उपमन्यु गोत्रायाः सोनपति प्रेताया समिंडीकरण निमित्तिक उपमन्यु गोत्राणां पितामही केवला देवी प्रपितामही अमची देवी वृद्ध प्रपितामही अमची देवी नाम श्राद्ध संबंधिनो विश्वे देवाय तदन्नं शोभकरणं वो नमः। प्रेतासन अपसभ्य बायां घुटना मोड़े दहिना खड़ा करें मोरा तिल जल लें। माता जी के स्वरूप का दर्शन ध्यान करते हुए उनको बुलाइए, आसन दीजिए। अद्य श्राद्धकर्ता मातु मनु गोत्राया सोनपति प्रेताया सुबिंदीकरण श्राद्धेदमासनं ते मया दीयते तोपतिष्ठिताम्। अपता सुरक्षा गुंग सुवेदिकताः आयंतुना पितरा सौम्यासु अग्निवाता पशुदेवयानय यस्मिन् यज्ञ सुधयामदन्तोद् गुरुन्त देवन्त समान अर्घपात्र ओम या दिव्यापा पैसा संभूर्यांतर्जाउर्वाद वीर्या हिरण्यवरणाय दीयास्थानापाः शिवाः सा सोना स्वभा भवन्तु। अद्य श्राद्धकर्ता मातः उपमन्यु गोत्रे सोनपति प्रेते सबिंदीकरण श्राद्धे हस्तर्घाते मया दीयते तोपतिष्ठिताम्। जला बचाए तो यह जो है मेलन के बिना। पितरों का आसन अद्य श्राद्धकर्ता मातुः उपमन्यु गोत्रायाः सोनपति प्रेताया सबिंदीकरण निमित्तिक श्राद्धे उपमन्यु गोत्राणाम पितामही केवला देवी प्रपितामही अमकी देवी वृद्ध प्रपितामही अमकी देवी नाम इदमासनम ते स्वधा। आसन रखवा दीजिए तीनों। ओम पितृनि आवाहिस्से उसंतस्त्वा निधिमयि संत्वा समीधिमयि असुन सतावा पितृनविषे तवे अपहता सुरार्चागुं सुवेद गतार्घपात्र ओम या दिव्यापा वैशा संभूर्यांतर्जाउर्वाद वीर्या हिरण्यवरणाय गियास्थानापाः शिवा सा गुं सोहना स्ववा भवन्तो। अद्य श्राद्धकर्ता मातु मनु गोत्रायाः सोनपति प्रेताया सुबिंदीकरण निमित्तिक श्राद्धे उपमन्यु गोत्र पितामही केवला देवी एक हस्तर्घाते स्वधा। ओम या दिव्यापा वैशा संभूर्यांतर्जाउर्वाद वीर्या हिरण्यवरणाय गियास्थानापाः शिवा सा गुं सोहना स्ववा भवन्तो। अद्य श्राद्धकर्ता मातु उपमन्यु गोत्राया सोनपति प्रेताया सुबिंदीकरण निमित्तिक श्राद्धे उपमन्यु गोत्र प्रपितामही अमकी देवी एक हस्तर्घाते स्वधा। एक बैठो ओम करा। ओम या दिव्यापा वैशा संभूर्यांतर्जाउर्वाद वीर्या हिरण्यवरणाय गियास्थानापाः शिवा सा गुं सोहना स्ववा भवन्तो। अद्य श्राद्धकर्ता मातु उपमन्यु गोत्रायाः सोनपति प्रेताया सुबिंदीकरण निमित्तिक श्राद्धे उपमन्यु गोत्रे वृद्ध प्रपितामही अमकी देवी एक हस्तर्घाते स्वधा। भैया जल मिलवावा। हाँ प्रेत वाला जो ना पितृ वाले मिलवावा। ये समाना समनसा पितरो यम राज्ये तेषां लोका सुधा नमो यज्ञो देवेषु कल्पताम। ये समाना समनसो जीवा जीवेश मामकाः तेषां गुण शरीरमयी कल्पतास्मिन् लोके सद्गुण समाः। माता जी आप मृत्यु लोक में आकर के इसी लोक में पूर्वजों के साथ सम्मिलित हो, आपको पितृलोक की प्राप्ति हो। ये समाना समनसो पितरो यमराज्ये तेषां लोका सुधानमो यज्ञो देवेश कल्पताम। ये समाना समनसो जीवा जीवेश मामकाः तेषां गुण शरीरमयी कल्पतास्मिन् लोके सद्गुण समाः। भैया तीनों और का पात्र जो होना है पूर्वजन वाला पलटवा गया। पितृ स्थान मासी पूजन कैले ये तो बताइए। का अपने पुरोहित को बुलाइए, गणेश गौरी का पूजन उनसे करवाना चाहिए। हाँ उनको फोन कर दीजिए। अब वो कहाँ तो अलग विषय आए, आप नहीं कर सकते। वो कहाँ जो ना भैया पूजा जायज करा दिया। अरे बे लागे आधा घंटा। तो 1.5 घंटा में वो करी है अगर फोनवा के पहले उचित our हैं जी। सपिंडी कह दिया पूजा होत बा है, एक बाद ये सब भोजन करी है, आधा घंटा लगे। हाँ विपुल कहा तई सपिंडी के आसन पूजा होता है। हाँ अरे पिंडदान होए के बाद जैसे भोजन करी है, चला आप करावा जाऊँ ना जैसे होए फिर है बताया कोई के भैया संकल्प बोली दिया ले हैं। अद्य श्राद्धकर्तः मातुः उपमन्युगोत्रायाः सोनपति प्रेताय संबंधीकरण निमित्तिक श्राद्धे पितामही केवला देवी प्रपितामही अमकी देवी वृद्ध प्रपितामही अमकी देवी एतानि गंधादीनि तेभ्यः सुरा छोड़ दें। जल से मंडल यथा चक्राय जो विष्णु त्रैलोक्यम परिरक्षति एवं मंडलम तोयन्तु सर्वभूतानि रक्षतु। पात्र लंबन भोजन कराएं। प्रवीर पात्रम दौर विधानम ब्राह्मण मुखे अमृते अमृतम व्योम स्वाहा। इदम विष्णुर्वचक्रमे त्रेधा निदधे पदम समूर्ण वटवागुम सुरे स्वाहा। कृष्ण कव्यम दम रक्षमदीयम भोजन कराएं। इदमन्नम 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 इदमाज्यम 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 इमापा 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 इदम कव्यम इदम कव्यम इदम कव्यम। अपटा सुरा रक्षा गुण सुबेद गदा प्रेत आसन के संकल्प करें। अद्य श्राद्ध कर्ता मातः सोनपति प्रेते शबंदीकरण श्राद्धेदमन्नम सोपकरणम ते मया दीयन्ते तो उपतिष्ठन्ताम। पूर्वजन माना संकल्प करें। अद्य श्राद्धकर्तः मातुः उपमन्युगोत्रायाः सोनपति प्रेतायाः सबंदीकरण निमित्तिक श्राद्धे पितामही केवला देवी प्रपितामही अमकी देवी वृद्ध प्रपितामही अमकी देव्यायतानि अन्नानि सोपकरणानि सुभ्यम स्वधा। बिचर पिंड निकलो भैया। हमारे कुल में, गोत्र में, परिवार में कोई जहर खा के मरे हो, फांसी लगा के मरे हो, अस्त्र शस्त्र के द्वारा मरे हो, या किसी दुर्घटना में मरे हो, अतृप्तता के कारण इधर उधर विचरण कर रहे हैं, उनकी तृप्ति नहीं हुई है, तो आकर के विकिर पिंड में भोजन को ग्रहण करें। हम जो अपने माता जी के निमित्त पिंड दानात्मक सुकर्म को कर रहे हैं, उसमें कोई विघ्न बाधा उपद्रव उत्पन्न ना हो। ओमनग्निदग्धा से जीवा प्रदग्धा कुले मम भूमौ दत्तेन तृप्यन्तो तृप्तायांत पराम गतिम। औने जन बना है गुरु है, चला दोना होए लाइन दोनों उन नहीं ना, तो जौन है बनवा का कर। वही ओकर पापा दोनों ठिकवा नहीं देते हैं कि ये को दान गुरु का दोनों लावत है। अब आप वो हाथ गोड़ धोवा, वह मजा हाथ पैर धोवा हो नाऊ। तू हाथ धो दोनों रह जाता है। चांदी के सलाका आई है पिंडा काटे बिना, ओका निकाल के धरे रहा। ठीक है। दे जाओ, नहीं दे दे निकाल दे। दे जाओ दे जाओ, नहीं दे जा, सब नहीं लगा लगे, सब लागे हूँ। हाँ सब नहीं किया। पानी ले आओ, एम सब है। अतनील घनश्यामं नलिलायतलोचनं स्मरामि पुण्डरीकाक्षं तेन यसनातो भवाम्यहं। केशवाय नमः, माधवाय नमः, नारायणाय नमः। चला पैंती बहन के बेदी सींचा। अयोध्या मथुरा माया काशी कांची अवंतिकापुरी द्वारावती चैव सप्तैता मोक्षदायिकः। हाँ हाँ, अयोध्या मथुरा माया काशी कांची अवंतिकापुरी द्वारावती चैव सप्तैता मोक्षदायिकः। अपता सुरा रक्षा गुंग सुबेद खदा देखा कह दिया, अग्नि घुमा दिया। ओम ये रूपाणि प्रतिमुंचमाना सुरा संता सुदया चरण निपुरा पुरो निपुरो ये भरंत अग्निष्ठान लोकान पुरद्या तस्मात्। औनेजन अद्य श्राद्धकर्ता मातः उपमन्युगोत्रे सोनपति प्रेते सबिंदीकरण श्राद्धे प्रेत पिंडस्थाने अत्र मुनिनीक्षते मया दीयते तोपतिष्ठिताम। नियत पिंडदान बाया घुटना मोड़ा दहिना खड़ा करा। अद्य श्राद्धकर्ता मातः उपमन्युगोत्रे सोनपति प्रेते सपिंडीकरण श्राद्धे एक पिंडः ते मया दीयते तोपतिष्ठिताम। पिंडा छोड़ दिया, श्वास छोड़ दिया पिंडा पे। अत्र पितर्माद्य सुधा भाग मा वृखाय अमी मदंत पिता था भाग मा वृखाय प्रत्योने जान। अद्य श्राद्ध कर्ता मातः उपमन्यु गोत्रे सोनपति प्रेते सपिंडीकरण श्राद्धे पिंडे अत्र प्रत्योने निच्छुते मया दीयते तोपतिष्ठिताम। कच्चा सूत चढ़ाया गया। अद्य श्राद्ध कर्ता माता उपमन्यु गोत्रे सोनपति प्रेते सपिंडीकरण निमित्तिक श्राद्धे पिंडे एतद्वासास्ते मया दीयते तोपतिष्ठिताम। कोई कहती भैया चला औने जन। अद्य श्राद्ध कर्ता मातुः उपमल्लुगोत्राय सोनपति प्रेताय पिंडीकरण निमित्त श्राद्धे एष पिंडस्थानेषु उपमन्युगोत्रा पितामही केवला देवी प्रपितामही यमकी देवी वृद्ध प्रपितामही यमकी देवी अत्रवने निगध्वं युष्मभ्यं स्वधा। पिंडदान बाया घुटना मोड़े दहिना खड़ा करें पिंडा लेवें। हाँ हाँ पूर्वजों का ध्यान करते हुए माता जी को पितृ पंक्ति में मिलाने के लिए, प्रेत से पितृ बनाने के लिए प्रार्थना करिए। हाँ, अद्य श्राद्धकर्ता मातुः उपमन्युगोत्रायाः सोनपति प्रेताया पिंडीकरण निमित्त श्राद्धे उपमन्युगोत्रे पितामही केवला देवी एक पिंडा ते स्वधा। दूसरा पिंडा अद्य श्राद्धकर्ता मातुः उपमन्युगोत्रायाः सोनपति प्रेताया पिंडीकरण निमित्त श्राद्धे उपमन्युगोत्रे प्रपितामही यमकी देवी एक पिंडा ते स्वधा। दूसरा पिंडा अद्य श्राद्धकर्ता मातुपमन्युगोत्रायाः सोनपति प्रेताया पिंडीकरण निमित्त श्राद्धे उपमन्युगोत्रे वृद्ध प्रपितामही यमकी देवी एक पिंडा ते स्वधा। लेप भाग भुजस तृप्यंतो बाईं तरफ गर्दन घुमाई के श्वास छोड़ा। अत्र पितरो मादिध्वम था भाग मा वृथाय ध्वम अमी वदंत पितरो था भाग मा वृथाय घट। प्रत्योनियजन अद्य श्राद्धकर्ता मातुः मन्युगोत्राया सोनपति प्रेताया पिंडीकरण निमित्त श्राद्धे एक पिंडेषु पितामही केवला देवी प्रपितामही यमकी देवी वृद्ध प्रपितामही यमकी देवी अत्र प्रत्योनि निगध्वम युष्मभ्यं स्वधा। नीवी निकाल के विसर्जन वस्त्रादि चढ़ा करके पिंड का पूजन करें। एतत्ते वासाः अद्य श्राद्धकर्ता मातुः मन्युगोत्रायाः सोनपति प्रेताया पिंडीकरण निमित्त श्राद्धे पिंडे केवला देवी पितामही अमकी देवी प्रपितामही अमकी देवी वृद्ध प्रपितामही वसांस युष्मभ्यं स्वधा। पिंड पूजन हो जाए। पानी जी बताया। जहाँ इनको आचार्यों को बैठ करके भोजन करना है वहाँ कुछ बिछवाइए। थोड़ा सा पहले जल छिड़कवा दीजिए, इसके बाद कुछ बिछवा करके व्यवस्था वहाँ बनवाइए। भैया चांदी के तार रुकेगी जो ना पिंडा कटाए कि मिलवावा। उधर ही ठीक बात साफ बात। हाँ, पिंडा जो है नाई से पूछ करके भैया पिंड का 3 भाग करें। जो प्रेत पिंड है माता जी वाला जो आपका पिंड है उसको 3 भाग में बांट करके एक एक भाग पितरों में मिलाइए। इसी को पितृमेलन पितृमिलाई कहा जाता है। थोड़ा और बाकी नहीं हो, देखिए कैसे चलती है, दिखावा मौका तो ये समझ लिया। वहीं तो कहत है वही करिए नाम नहीं बस वही तो दिन। लिखो तो गिलन मोबाइल ना हो लोग बताइए ज्यादा एक एक भाग जो है यही मिलाएंगे जो है पिंडा का। ये समाना समनसा पितरो यमराज्ये तेषां लोकासुरा नमो यज्ञौ कल्पताम। ये समाना समनसो जीवा जीवेश मामकाः तेषां गुंग शरीरमयी कल्पता अस्मिन् लोके सद्गुण समाः। पिंडा मिलाते हुए जो है भैया रखते चले जाइए। हाँ ठीक है। ये समाना समनसो जीवा जीवेश मामकाः तेषां गुंग शरीरमयी कल्पता अस्मिन् लोके सतगुंग समाः। भैया पिंड मिलन हो गया। ये समाना समनसो जीवा जीवेश मामकाः तेषां गुंग शरीरमयी कल्पता अस्मिन् लोके सद्गुण समाः। मिला दिए हैं। संकल्प करें। संकल्प मोटक तिल जल अद्य श्राद्धकर्तः मातः उपमन्यु गोत्रायाः सोनपति प्रेतायाः प्रेतत्व विमुक्ति कामनया पितामही केवला देवी प्रपितामही अमकी देवी वृद्ध प्रपितामही नाम अमकी देवी पिंडेन सा संयुज्यतामनेन समलेन वसुलोक प्राप्तिरस्तु रुद्रलोक प्राप्तिरस्तु आदित्य लोक प्राप्तिरस्तु। छोड़ दीजिए। अब भैया पूजन करवा दीजिए पिंड का जो मिलवाए हैं। एकोनगता प्रेत पितस्तंदरामिव शिवमस्तवति शेषाणां जायतां चिरजीविनां समानी आकूति समाना हृदयानिवः समानमस्तु वो यथा वा सुसहासति सुपितृलोकं गच्छ त्वं प्रेतत्वं सुपरित्यज्य स्वकीय पितृभिः साकं विहरतं यथा सुखम्। भैया पूजन हो जाए तो विश्व देव आदि देवताओं के ऊपर वही जो है भोजन पत्ता पे जल पुष्प जौ हाँ भगवान वाला पहले सभ्य हो के कैली जलियो सही कैली। शिवापासंतु सोमनस समस्त अक्षतम चारिष्टम चास्तु। वहां चढ़ा करके अब सब हो करके इस तरफ कर लें। हाँ, अब सब होकर के इस तरफ करें। शिवापासन्तु सौमनस्यमस्तु अक्षतं चारिष्टं चास्तु। अद्य श्राद्धकर्ता मातु उपमन्युगोत्रायाः सोनपति प्रेतायाः सपिंडीकरण निमित्तिक श्राद्धे उपमन्युगोत्रा पितामही केवला देवी प्रपितामही अमकी देवी व्रज प्रपितामही अमकी देवी दत्त तदन्नपानादिकम अक्षयमस्तु। गंगा जल चढ़ावें, जनेऊ सही कर लें, गंगा जल चढ़ाएं। अघोरा पितरा संतु गोत्रम नो वर्धन्ताम दातारो नो वर्धन्ताम वेदा संत चा श्रद्धा चानो मा व्यग्वट बहुदेयम चानो अस्वन्नम चानो भवेत् तिथिलभेमहि याचिता रचना सन्तु वाचा याचि कंचनेता सत्यासीता सन्तु संत श्वेता सत्यासीता। हे भगवती गंगा, जैसे भागीरथी जी अपने पूर्वजों के उद्धार के लिए आपको मृत्युलोक में आवाहित किया और आपने उनके पूर्वजों का उद्धार किया, मुक्त किया उनको, ऐसे ही हम आपका आवाहन कर रहे हैं। आपके द्वारा हमारी माता जी को परम गति की प्राप्ति हो। हे भगवती गंगा, आपकी कृपा प्रसाद से हमारे कुल की, गोत्र की, धन की, यश की, कीर्ति की वृद्धि हो। हमारे कुल गोत्र में वेद के पढ़ने वाले हों, श्रद्धा विश्वास से देव पितृ पूजन करने वाले हों। ओम ऊर्जम वहंते रमतम घृतम पया की लालम परिसुतम सदा तर्पित में पितृनी। सूंघ लिया पिंडा, बेदी लीपा, जनेऊ सही कही के हाँ लिपा दिया। और एक भैया अर्घ पात्र सीधा करा के गांठ खुलवा दिया। अर्घ पात्र संचालन। बेदी सींचें, बेदी पे 9 4 राम लिखें, पूजन करें जनेऊ सही करके। शांताकारं भुजगशयनं पद्मनाभं सुरेशम विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगभिर्ध्यानगम्यं वंदे विष्णुं भवभयहरं सर्वलोकैकनाथं। 3 बार कहिए विष्णवे नमः, विष्णवे नमः, विष्णवे नमः। शंखाय नमः, चक्राय नमः, गदाधराय नमः। वसंताय नमस्तुभ्यं ग्रीष्माय च नमो नमः। हेमंताय नमस्तुभ्यं नमस्ते शिशिराय च वर्षाभ्यः सरसंग रवे च नमः। सदायुः प्रजां धनं विद्यां स्वर्गं मोक्षं सुखानि च प्रयच्छन् तथा राज्यं नृणां प्रीता पितामह आयु पुत्राणि सा स्वर्गं कीर्तिं पुष्टि बल श्रियं पशून् सुख धन धान्यं च प्राप्नुयात् पितृपूजनात्। अब आप जो है जनेऊ सही करके इस तरफ घूम जाइए भगवान नारायण की तरफ। वह उमा भैया के पात्रुआ मऊ जो ना है जो दलवाई के संचालन कराए जाए के त्रिकुश जो जल ले लें, कुछ दक्षिणा ले लें। अर्घ श्राद्ध कर्ता मातु उपमन्यु गोत्राया सोनपति प्रेताया सपिंडीकरण निमित्तिक श्राद्धे उपमन्यु गोत्राणाम पितामही केवला देवी प्रपितामही अमकी देवी प्रपितामही नाम अमकी देवी नाम श्राद्ध संबंधिनो विषवे देवा नाम कृतैतश्राद्ध प्रतिष्ठातम दक्षिणा द्रव्यम वत्स गोत्राय सरजू प्रसाद शर्मणे ब्राह्मणाय संप्रददे। हो गया। भैया हो, अब आप घुमा दक्षिण। अपसभ्य हुआ, अपसभ्य है ना। हाथ में मोरा तिल जल लिया, कुछ पैसा लिया, वह जाके तरी छुआ। अद्य श्राद्ध कर्ता मातुः उपमन्यु गोत्राया सोनपति प्रेताया च बिंदीकरण निमित्तिक श्राद्धे उपमन्यु गोत्राणाम पितामही प्रपितामही प्रपितामही नाम देवी नाम श्राद्ध संबंधिनो उत्तमो उत्तम लोक प्राप्ति कामनया इमम अन्नम तदक्षिणाकम वत्स गोत्राय सरजू प्रसाद शर्मणे ब्राह्मणाय संप्रददे। दे दिया नहीं आचार्य जी का। श्राद्धि के दक्षिणा दे दिया इनका कुछ। अब बोल तो दे भाई, का बोल अब वो का आप बतावा, हम बोल रहे संकल्प हुआ। अद्य श्राद्ध करता मातु हो गया हो या ये जो ना है भैया दिया बुझा गया। आज दीपक बुझाओ, दीपक खोलाओ। जो दीप जल रहा है एक बार में जो है मार दीजिए, सीधा बुझ जाए दीपक। पानी भरा हमारा बुझ गया, लोटा बजाए जा बाजी बाजी और बाजी नो नो धनुष विप्रामृता दज्ञा समद्वा मातुम प्रप्तायात पद्दुर्देवया नहीं ही जनेऊ सही कह के हाथ जोड़ लिया, भगवान को प्रणाम कर लिया। देवता व्यापित विश्व महायुग देवचान मा स्वाहाय सुधाय नित्यमेव नमो नमः। मंडप को परिक्रमा कर लिया, ऐसे घूम लिया तीन दानी। पापानि जन्मांतर्गतानि जातानि सर्वाणि दर्शन प्रदक्षिण परिक्रमे सब हो गया। स्वर्गम पुष्टिम बल श्रियम जितना ज्यादा से ज्यादा धन मिलेगा, कीर्ति आपकी होगी, यश आपका होगा, हमारा कुछ नहीं होगा। मंडप से लक्ष्मी और कुबेर कहीं ना जाए। अच्छा, बाकी सब जाए, बाकी सबके विसर्जन हो और दूसरे विसर्जन ना हो। चलो भैया भोजन की व्यवस्था बनवा हो गया तीन या खड़ा हुआ। 8 कदम आप सीधा जो है चलेंगे, इस भाव से चलेंगे कि भगवान नारायण जो है आगे हैं, उनके पीछे आपकी माता जी हैं, उनके पीछे आपकी आजी पराजी वृद्ध पराजी हैं, और आप 8 कदम चल के उनको विष्णुलोक के लिए भगवान नारायण के साथ विदा कर रहे हैं कि वो विष्णुलोक को जाएं। 8 कदम सीधा चलिए भगवान नारायण का ध्यान करते हुए। जहाँ पे पूर्ण हो जाए वहीं पे लोटा पलट दीजिएगा कि भगवान जी इससे आगे हम नहीं चल सकते हैं। अब आपको हमारे पूर्वजों को माता जी को अपने साथ ले करके अपने लोक को जावें, विष्णु लोक में सदैव ये वास करें। जल लोटवा पलट दिया 3 बार। वो जनिया कहा विष्णुवे नमः विष्णुवे नमः विष्णुवे नमः, हाथ जोड़ा। विष्णु स्मरणात् परिपूर्णा परिपूर्णतास्तु सांब सदा शिवाय नमः। थोड़ा सा चावल लेकर के जो कलश पे आप पूजन किए हैं ना, इन कलशों पे जो है थोड़ा थोड़ा चावल डाल दीजिए। यान्तु देवगणा सर्वे पूजा मादाय माम की विष्टकामना संसिद्ध्यर्थम पुनरागमनाय च आवाहिता देवा स्वास्वा स्थानं गच्छन्तु। लक्ष्मी कुबेरम धर्मम सरस्वतीं च विहाय। अब आचार्य जी भोजन कैली तो फिर विदाई हुई। आचार्य जी मोरा दे दिया दूध हो कुछ पैंती हुआ गणेश गौरी कलश नौकरा आज के पूजन के बिना। ये अशोक कहाँ है?